गत्वा बालकः क्रीडाङ्गणं गच्छति क्रीडति बालकः क्रीडाङ्गणं गत्वा क्रीडति बालकः विद्यालयं गच्छति पठति बालकः विद्यालयं गत्वा पठति बालकः पठति गृहम् आगच्छति बालकः पठित्वा गृहम् आगच्छति बालकः क्रीडाङ्गणं गच्छति क्रीडति बालकः क्रीडाङ्गणं गत्वा क्रीडति बालकः क्रीडति गृहम् आगच्छति बालकः क्रीडित्वा गृहम् आगच्छति पठति पठित्वा लिखति लिखित्वा क्रियापदकोष्टकं स्वीकुर्मः वदति वदति उक्त्वा पठति पठति लिखति पाठयति पाठयन्त्वा आगच्छति आगत्य सम्यक् नमति नत्वा मिलति मिलत्वा पृच्छति पृच्छता पृष्ट्वा कथयति कथयित्वा पिबति पीत्वा खादति खादित्वा गच्छति गत्वा क्रीडति क्रीडित्वा तरति तीर्त्वा सम्यक् अरविन्द महोदय अग्रे धावति धावित्वा चालति चलित्वा चलति चलित्वा चालयति चालयित्वा उत्पठति उत्पत्य पठति पठित्वा सम्यक् जयकुमार महोदय नीत्वति नयति नीत्वा नयति नीत्वा नयति नीत्वा आनयति आनीय सम्यक् आनीय नृत्यति नृत्यत्वा नर्तित्वा सम्यक् पश्यति पश्यति दृष्ट्वा गायति गीत्वा सम्यक् श्रेयस महोदय ध्यायति ध्यायति ध्यात्वा अनुभवति अनुभूय सम्यक् अवगच्छति अवगत्य भवति भूत्वा अस्ति भूत्वा वस्ति उषित्वा सम्यक् ईशा भगिनी वाक्यं बालकः उक्त्वा बालकः वदति पठति वाक्यं वदतु अस्तु चिन्ता नास्ति पुनः वदतु वदति उक्त्वा पठति पठित्वा लिखति लिखित्वा पाठयति पाठयित्वा आगच्छति आगत्य नमति नत्वा सम्यक् मौलिका वदतु मिलति मौलिका वदति वा शिवरञ्जनी भगिनी वदतु
मिलति मिलति मिलित्वा पचति पृच्छति पृच्छति पृष्ट्वा पृच्छति पृष्ट्वा सम्यक् अतयति कथयति कथयित्वा सम्यक् पिबति पीत्वा सम्यक् खादति खादित्वा गच्छति गत्वा सम्यक् सम्यक् दानिका भगिनी क्रीडति क्रीडित्वा तरति तीर्त्वा तीर्त्वा सम्यक् धावति धावित्वा चालति चालित्वा चालयति चालयित्वा सम्यक् शैली भगिनी उत्पतति उत्पतति उत्पत्य पतति पतित्वा नयति नीत्वा आनयति आनीय नृत्यति नर्तित्वा पश्यति दृष्ट्वा गायति गीत्वा सम्यक् ईश्वरी भगिनी अग्रे ध्यायति ध्यायति ध्यात्वा अनुभवति अनुभूय अवगच्छति अवगत्य भवति भूत्वा अस्ति भूत्वा वसति उषित्वा उत्तिष्ठति उत्थाय उपविशति उपविश्य आहवयति आहूय सम्यक् आहूय सम्यक् उत्तमम् वाक्यं वदामः बालकः पठति लिखति वाक्यं बालकः पठित्वा लिखति बालकः खादति लिखति बालकः खादित्वा लिखति बालकः वदति लिखति उक्त्वा लिखति बालकः लिखति गच्छति बालकः गच्छति बालकः लिखति वदति बालकः लिखित्वा गच्छति बालकः लिखति नमति बालकः लिखित्वा नमति बालकः नमति गच्छति बालकः नत्वा लिखति नत्वा गच्छति बालकः वदति गच्छति बालकः वदित्वा गच्छति बालकः उक्त्वा गच्छति क्रियापदकोष्टकं स्वीकुर्मः पुरतः स्थापयामः दृष्ट्वा वदामः बालकः उक्त्वा गच्छति बालकः पठित्वा गच्छति बालकः लिखित्वा गच्छति बालकः पाठयित्वा गच्छति बालकः आगत्य गच्छति बालकः नीत्वा गच्छति बालकः मिलित्वा गच्छति बालकः पृष्ट्वा गच्छति बालकः कथयित्वा गच्छति बालकः पीत्वा गच्छति बालकः खादित्वा गच्छति बालकः गत्वा गच्छति बालकः क्रीडित्वा गच्छति बालकः तीर्त्वा गच्छति बालकः धावित्वा गच्छति बालकः चलित्वा गच्छति बालकः चालयित्वा गच्छति बालकः उत्पत्य गच्छति बालकः पतित्वा गच्छति बालकः नीत्वा गच्छति
बालकः आनीय गच्छति गच्छति बालकः नर्तित्वा गच्छति गच्छति नर्तित्वा बालकः दृष्ट्वा दृष्ट्वा गच्छति दृष्ट्वा बालकः गीत्वा गच्छति गच्छति सम्यक् वाक्यं वदामः श्रीरञ्जिनी भगिनी बालकः पठति बालकः पठति लिखति बालकः पठित्वा लिखति बालकः लिखति वदति बालकः लिखित्वा वदति बालकः वदति गच्छति बालकः वदित्वा उक्त्वा उक्त्वा गच्छति बालकः गच्छति पठति बालकः गत्या गच्छति गत्वा गत्वा गच्छति गत्वा पठति पठति बालकः पठति आगच्छति बालकः पठित्वा आगच्छति बालकः आगच्छति पठति बालकः आगत्य पठति पठति सम्यक् उत्तमं स्ववाक्यं वदति वा भगिनी श्रीरञ्जिनी भगिनी एकनिमिषम् बालकः पठति वा लिखति पठित्वा लिखति बालकः पठित्वा लिखति बालकः नटित्वा मिलति बालकः पीत्वा खादति बालकः क्रीडित्वा आगच्छति सम्यक् उत्तमम् ईशा भगिनी एवं श्रृङ्खलारूपेण वदामः बालकः पठित्वा गच्छति बालकः गत्वा क्रीडति बालकः क्रीडित्वा पठति बालकः पठित्वा लिखति बालकः लिखित्वा खादति बालकः खादित्वा वदति एवं श्रृङ्खलारूपेण बालकः उक्त्वा पठति बालकः पठित्वा लिखति बालकः लिखित्वा धावति बालकः धावित्वा पीबति बालकः पीत्वा गच्छति बालकः गत्वा चलति बालकः चालित्वा आगच्छति चलति चलित्वा चालयति चालयित्वा भिन्नमस्ति बालकः पतित्वा रोदिति सम्यक् उत्तमं श्रेयस् महोदय अस्ति वा I can do it next time. Can I do it next time? ऋषभ वाणीदास महोदय बालकः पठित्वा लिखति बालकः लिखित्वा गच्छति बालकः गत्वा नमति बालकः नत्वा गायति बालकः गीत्वा पश्यति बालकः दृष्ट्वा खादति बालकः खादित्वा आगच्छति बालकः खादित्वा आगच्छति बालकः आगच्छति उपविशति बालकः आगत्य उपविशति बालकः उपविशति पठति बालकः उपविश्य पठति बालकः पठति उत्तिष्ठति बालकः पठित्वा उत्तिष्ठति बालकः उत्तिष्ठति गच्छति बालकः उत्थाय गच्छति उत्तमं दानिका बालकः खादित्वा पिबति बालकः पीत्वा वदति बालकः उक्त्वा क्रीडति बालकः क्रीडित्वा उपविशति बालकः उपविश्य चलति बालकः चालित्वा धावति बालकः धावित्वा
चालयति सम्यक् उत्तमम् अरविन्द महोदय अहम् उपयुज्य वदति वा अहं प्रातःकाले उत्थाय किं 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 करोति एवं वदतु अहम् उक्त्वा पठति हम्म, हम्म, अहम् उक्त्वा पठामि हम्म, अहं पठित्वा अहं पठित्वा लिखामि अहं लिखित्वा गच्छति अहं गत्वा क्रीडामि अहं क्रीडित्वा चलति अहं चलित्वा नमामि अहं उत्तमम् सम्यक् शैली भगिनी पुत्रः पुत्री छात्रः छात्रा जनकः जननी तत्सर्वम् उपयुज्य वदामि अहम् उपयोगम् वदतु अहं कलालयं गच्छामि अहं गत्वा पठामि अहं पठित्वा लिखामि अहं लिखित्वा आगच्छामि अहम् आगत्य खादामि अहं खादित्वा पिबामि अहं पीत्वा क्रीडामि अहं क्रीडित्वा कला आपणं गच्छामि सम्यक् उत्तमम् ईश्वरी भगिनी जनकः पाठयित्वा गच्छति जनकः पीत्वा क्रीडति बालकः तीर्त्वा बालकः तीर्त्वा चालयति जननी लिखित्वा जननी लिखित्वा वदति सम्यक् उत्तमं श्रेयस महोदय वक्तुं प्रयत्नं करोति वा अहं पाठयित्वा गच्छामि अहं पीत्वा गच्छामि सम्यक् अहं लिखित्वा वदामि उत्तमं सम्यक् जयकुमार महोदय अस्ति वा अस्ति मौलिका वदति वा मौलिका बालकः पठित्वा लिखति बालकः लिखित्वा वदति वा मौलिका वाक्यं बालकः आगत्वा पठति आगत्य पठति सम्यक् पठित्वा क्रीडति बालकः क्रीडित्वा कार्यानं चालयति उत्तमं बालकः चालयति कार्यानं चालयित्वा कार्यालयं गच्छति सम्यक् उत्तमं सम्यक् उत्तमम् एवं कथम् अभ्यासं कुर्मः बालकः उक्त्वा पठति बालकः पठित्वा लिखति बालकः लिखित्वा पाठयति बालकः पाठयित्वा आगच्छति बालकः आगत्य नमति बालकः नत्वा मिलति बालकः मिलित्वा पृच्छति एवं जिग्जाग् वयम् अनेकानि वाक्यानि वक्तुं शक्नुमः अस्तु बालकः विद्यालयं गच्छति पठति बालकः विद्यालयं गत्वा पठति बालकः विद्यालयं गच्छति पठति बालकः पठनार्थं विद्यालयं गच्छति बालकः किमर्थं विद्यालयं गच्छति बालकः विद्यालयं गच्छति पठति बालकः पठितुं
विद्यालयं गच्छति बालकः पठितुं विद्यालयं गच्छति बालकः क्रीडाङ्गणं गच्छति क्रीडति बालकः क्रीडितुं क्रीडाङ्गणं गच्छति क्रीडति क्रीडितुं पठति पठितुं जननी मन्दिरं गच्छति पूजां करोति जननी पूजां कर्तुं मन्दिरं गच्छति करोति कर्तुं सहोदरः भोजनालयं गच्छति मित्रं मिलति सहोदरः मित्रं मेलितुं भोजनालयं गच्छति मिलति मेलितुं पुत्रः नदीं गच्छति स्नानं करोति पुत्रः स्नानं कर्तुं नदीं गच्छति पुनः करोति स्नानं करोति स्नानं कर्तुम् अन्तिमस्तम्भः अस्ति तस्य अभ्यासः अस्ति वदति वक्तुं पठति लिखति लेखितुं पाठयति पाठयितुं आगच्छति आगन्तुं नमति नन्तुं मेलितुं पृच्छति प्रष्टुं कथयति कथयितुं पिबति पातुं खादति खादितुं गच्छति गन्तुं क्रीडति क्रीडितुं तरति तरितुं धावति धावयितुं चलति चलितुं चालयति चालयितुं उत्पतति उत्पतितुं उत्पतितुं पतति पतितुं नयति नेतुं आनयति आनेतुं नृत्यति नर्तुं पश्यति द्रष्टुं सम्यक् गायति गातुं सम्यक् उत्तमं सम्यक् श्रीरञ्जनी भगिनी वदतु वदति वदति वक्तुं पठति पठितुं लिखति लिखितुं लेखितुं पाठयति पाठयितुं आगच्छति आगन्तुं सम्यक् उत्तमम् ईशा भगिनी नमति ननतुं मिलति मेलितुं पृच्छति प्रष्टुं कथयति कथयितुं पिबति पातुं खादति खादितुं सम्यक् ईश्वरी भगिनी गच्छति गन्तुं क्रीडति क्रीडितुं क्रीडति क्रीडति क्रीडितुं तरति तरितुं धावति धावितुं चलति चलितुं चालयति चालयितुं उत्पतति उत्पतितुं पतति पतति पतितुं नयति नेतुं आनयति आनेतुं नृत्यति नर्तितुं पश्यति द्रष्टुं गायति गातुं सम्यक् श्रेयस महोदय ध्यायति ध्यायतुं ध्यातुं अनुभवति अनुभवतुं अनुभवितुं अवगच्छति अवगच्छतुं अवगन्तुं गच्छति गन्तुम् अवगच्छति अवगन्तुम् ओके भवति भवितुं सम्यक् उत्तमम् अस्ति भवितुं समानं सम्यक् मौलिक पठति वा वसति
वसति वस्तुम् हम्म उत्थातुम् उत्तिष्ठति उत्तिष्ठति उत्थातुम् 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 उपविशति उपविष्टुम् उपवेष्टुम् उपवेष्टुम् आह्व- आहयति आह्वातुम् आह्वातुम् सम्यक् सम्यक् उत्तमम् अरविन्द महोदय अग्रे उद्घाटयति उद्घाटयति उद्घाटयितुं कर्तयति कर्तति कर्तयितुं कर्तयितुं पचति द्रष्टुं परिवेशयति परिवेशयितुं प्रक्षालयति प्रक्षालयितुं पूरयति पूरयितुं सम्यक् उत्तमं दानिका भगिनी इच्छति इच्छति एष्टुम् सूचयति सूचयति सूचयितुम् स्मारयति स्मारयितुं स्मरति स्मारतुं चिन्तयति चिन्तयितुं सम्यक् ऋषभवाणीदास महोदय स्थापयति स्थापयति स्थापयितुं धारयति धारयितुं प्रेषयति प्रेषयितुं हसति हसितुं प्रीणयति प्रेणयितुं रचयति रचयितुं रचयति रचयितुं सम्यक् जयकुमार महोदय द्वेषयति द्वेषयति द्वेषयितुं निन्दति निन्दितुं ताडयति ताडयितुं तर्जयति तर्जयितुं दुष्यति दुष्यितुं दूषयति दूषयितुं दूषयति दूषयितुं त्यजति त्यजयितुं त्यक्तुं त्यक्तुं त्यजयति त्यक्तुं अटति अटितुं करोति करोतुं कर्तुं कर्तुं करोति कर्तुं शृणोति शृणोति श्रोतुं ददति ददाति ददाति दातुमं दातुं ददाति दातुं जानाति जानाति ज्ञातुं सर्वे उक्तवन्तः वा अन्य सर्वे उक्तवन्तः वा ईश्वरी भगिनी उक्तवती वा शक्नोति शक्नोति सक्तुं स्वीकरोति स्वीकर्तुं गृह्णाति ग्रहीतुं क्रीणाति क्रेतुं रोदिति रोदितुं सम्यक् उत्तमं वाक्यं वदामः बालकः विद्यालयं गच्छति पठति बालकः पठितुं विद्यालयं गच्छति बालकः विद्यालयं गच्छति लिखति बालकः लिखितुं लेखितुं विद्यालयं गच्छति बालकः क्रीडाङ्गणं गच्छति क्रीडति बालकः क्रीडाङ्गणं गच्छति सहोदरः भोजनालयं गच्छति खादति सहोदरः खादितुं भोजनालयं गच्छति सहोदरः भोजनालयं गच्छति मित्रं मिलति सहोदरः मेलितुं मित्रं भोजनालयं गच्छति जननी मंदिरं गच्छति पूजां करोति जननी मन्दिरं गच्छति जननी पूजां कर्तुं मन्दिरं गच्छति जननी आपणं गच्छति पुष्पम् आनयति जननी आनेतुं आपणं गच्छति
पुत्री वाटिकां गच्छति पुष्पम् आनयति पुत्री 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 पुष्पम् पुष्पम् आनेतुं आनयितुं वाटिकां गच्छति वाटिका आं गच्छति। वाटिकां गच्छति। गच्छति। कथं वाक्यानि वदामः? बालकः वक्तुं गच्छति, बालकः पठितुं गच्छति, बालकः लेखितुं गच्छति। केवलं गच्छति इति क्रियापदं योजयामः। बालकः वक्तुं गच्छति, बालकः पठितुं गच्छति, पठितुं गच्छति, बालकः बालिका लेखितुं लेखितुं गच्छति, गच्छति, बालिका बालकः पठितुं पाठयितुं गच्छति, गच्छति, बालकः आगन्तुं गच्छति, गच्छति, बालकः नन्तुं गच्छति, गच्छति, बालकः मेलितुं गच्छति, गच्छति, बालकः प्रष्टुं गच्छति, प्रष्टुं गच्छति, बालकः कथितुं कथयितुं गच्छति, गच्छति, बालकः पातुं गच्छति, बालकः खादितुं गच्छति, बालकः गन्तुं गच्छति, बालकः क्रीडितुं गच्छति, गच्छति, बालकः तरितुं गच्छति, बालकः धावितुं धावितुं गच्छति, बालकः चलितुं गच्छति, गच्छति, बालकः चालयितुं गच्छति, बालकः उत्पतितुं उत्पतितुं गच्छति, बालकः पतितुं गच्छति, बालकः नेतुं गच्छति, बालकः आनेतुं गच्छति, बालकः नर्तितुं गच्छति, बालकः द्रष्टुं गच्छति, बालकः गातुं गच्छति। उत्तमं, सम्यक्। औरबिन्दु महोदय, पुत्रः जानाति, पुत्रः जानाति इति अस्ति, तत्र योजयतु मध्ये। पुत्रः जानातुं पुत्रः वक्तुं जानाति, वक्तुं जानाति, बालकः पठितुं जानाति, जानाति, बालकः लेखितुं जानाति, बालकः पाठयितुं जानाति, जानाति, गच्छति जानाति, सम्यक्, उत्तमम्। दानिका भगिनी, शक्नोति, पुत्रः शक्नोति, पुत्रः शक्नोति, पुत्रः आगन्तुं शक्नोति, पुत्रः नन्तुं शक्नोति, पुत्रः मेलितुं शक्नोति, पुत्रः प्रष्टुं शक्नोति, पुत्रः कथयितुं शक्नोति। सम्यक्। ईश्वरी भगिनी, इच्छति, पुत्रः पातुम् इच्छति, पुत्रः खादितुम् इच्छति, पुत्रः गन्तुम् इच्छति, पुत्रः क्रीडितुम् इच्छति, पुत्रः तरितुम् इच्छति, पुत्रः गच्छति, इच्छति, जानाति, शक्नोति, आगच्छति अपि वक्तुं शक्नुमः। ईशा भगिनी, पुत्रः क्रीडितुम् आगच्छति, पुत्रः तरितुम् आगच्छति, पुत्रः धावितुम् आगच्छति, पुत्रः चलितुम् आगच्छति, पुत्रः चालितुम् आगच्छति, पुत्रः उत्पतितुम् आगच्छति। सम्यक्, उत्तमम्। श्रीरञ्जिनी भगिनी, जानाति, गच्छति, शक्नोति, इच्छति, किमपि स्वीकृत्य वदतु। पुत्रः प्रष्टुम् आगच्छति, पुत्रः
कथयितुम् आगच्छति पुत्रं पातुम् आगच्छति पुत्रः खादितुम् आगच्छति पुत्रः गन्तुम् आगच्छति पुत्रः सम्यक् श्रेयस महोदय उत्तिष्ठति पुत्रः पुत्रः पिबतुम् पातुम् उत्तिष्ठति उष्टयति उत्तिष्ठति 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 सम्यक् पुत्रः पिबतुम् पातुम् उष्टिष्ठति चिन्ता नास्ति प्रयत्नं करोतु उत्तिष्ठति उत्तिष्ठति पुत्रं खादितुम् उत्तिष्ठति पुत्रं गायतुम् उत्तिष्ठति गातुम् उत्तिष्ठति पुत्रं तरितुम् उत्तिष्ठति उत्तमं सम्यक् शैली भगिनी उपविशति बालकः नन्तुम् उपविशति बालकः मेलितुम् उपविशति बालकः प्रष्टुम् उपविशति बालकः कथयितुम् उपविशति बालकः पातुम् उपविशति बालकः खादितुम् उपविशति बालकः गन्तुम् उपविशति बालकः क्रीडितुम् उपविशति बालकः ऋषभवाणी महोदय उत्तिष्ठति उपविशति तिष्ठति बालकः नत्वा नन्तुं तिष्ठति बालकः मेलितुं तिष्ठति बालकः प्रष्टुं तिष्ठति बालकः कथयितुं तिष्ठति बालकः पातुं तिष्ठति बालकः खादितुं तिष्ठति सर्वे उक्तवन्तः वा अरविन्द महोदय वदतु स्ववाक्यं वदतु जानाति शक्नोति इच्छति उक्तवान् किल भवान् बालकः क्रीडितुं जानाति बालकः लेखितुं शक्नोति बालकः लेखितुं शक्नोति बालकः इच्छति जानाति गच्छति बालकः खादितुम् इच्छति बालकः पठितुं जानाति बालकः चलितुं धावति न चलितुं धावति इति चलित्वा धावति इति बालकः चलितुं आगच्छति सम् अन्य कोऽपि वक्तुम् इच्छति वा स्वाति इति का अस्ति स्वाति भगिनी अस्ति वा का अस्ति अस्तु अन्य कोऽपि वक्तुम् इच्छति चेत् वदतु पठति पठितुं वक्तुं लेखितुं गन्तुं नन्तुं पातुं द्रष्टुं प्रष्टुं सर्वे उक्तवन्तः वा वक्तुम् इच्छति वा बालकः पठितुं गच्छति बालकः लेखितुं गच्छति बालकः खादितुं गच्छति अस्तु बालकः वक्तुं गच्छति बालकः उक्त्वा आगच्छति बालकः पठितुं गच्छति बालकः पठित्वा आगच्छति बालकः लेखितुं गच्छति बालकः लिखित्वा आगच्छति अग्रे बालकः पाठयितुं गच्छति बालकः आगच्छति नन्तुं
बालकः नन्तुं गच्छति गच्छति बालकः नत्वा आगच्छति आगच्छति बालकः बालकः मेलितुं मेलितुं गच्छति गच्छति मिलित्वा मिलित्वा आगच्छति आगच्छति बालकः बालकः प्रष्टुं गच्छति बालकः पृष्टुं पृष्ट्वा गच्छति बालकः आगच्छति पृष्ट्वा बालकः आगच्छति कथयितुं गच्छति कथयितुं बालकः गच्छति बालकः कथयित्वा कथयित्वा आगच्छति आगच्छति बालकः पातुं पातुं गच्छति गच्छति बालकः बालकः आगच्छति आगच्छति बालकः खादितुं बालकः खादितुं गच्छति बालकः खादित्वा खादित्वा आगच्छति आगच्छति बालकः बालकः गन्तुं गन्तुं गच्छति गच्छति बालकः गत्वा आगच्छति आगच्छति बालकः बालकः क्रीडितुं गच्छति गच्छति बालकः बालकः क्रीडित्वा क्रीडित्वा गच्छति सम्यक् बालकः हम्म। तरितुं सम्यक् गच्छति इदानीं वाक्यत्रयं वदामः बालकः वक्तुं गच्छति बालकः वदति बालकः उक्त्वा आगच्छति बालकः पठितुं गच्छति बालकः पठति बालकः पठित्वा आगच्छति लिखितुं बालकः लेखितुं गच्छति गच्छति सः बालकः लिखति लिखति लिखित्वा लिखित्वा आगच्छति बालकः पाठयितुं बालकः पाठयितुं गच्छति बालकः पाठयति पठित्वा आगच्छति आगच्छति बालकः आगन्तुं गच्छति गच्छति बालकः आगति बालकः नत्वा बालकः आगच्छति गन्तुं बालकः मिलति बालकः मिलित्वा आगच्छति गच्छति बालकः मिलितुं गच्छति बालकः मिलति मिलित्वा आगच्छति सम्यक् आगच्छति बालकः कथयति बालकः कथयति कथयित्वा सम्यक् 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 दानिका भगिनी पातुं बालकः पतुं गच्छति बालकः पीबति बालकः पीत्वा आगच्छति बालकः खादितुं गच्छति बालकः खादति बालकः खादित्वा आगच्छति बालकः गन्तुं गच्छति बालकः गच्छति बालकः गत्वा आगच्छति सम्यक् श्रीरञ्जनी भगिनी क्रीडितुं बालकः क्रीडितुं गच्छति बालकः क्रीडति बालकः क्रीडित्वा आगच्छति बालकः तरितुं गच्छति बालकः तरति बालकः तरित्वा आगच्छति तीर्त्वा आगच्छति बालकः धावितुं गच्छति बालकः तावति बालकः तावित्वा आगच्छति सम्यक् ऋषभवाणीदास महोदय चलति ऋषभवाणीदास महोदय बालकः चलितुम् इच्छति बालकः चलति बालकः चलित्वा गच्छति बालकः चालयितुम् इच्छति बालकः चालयति बालकः चालयित्वा गच्छति बालकः उत्पतितुम् इच्छति बालकः उत्पतति बालकः उत्पत्य आगच्छति बालकः पतितुम् इच्छति बालकः पतति बालकः पतित्वा आगच्छति सम्यक् उत्तमं शैली भगिनी बालकः नेतुं गच्छति बालकः नयति बालकः नीत्वा आगच्छति बालकः आनेतुं गच्छति बालकः आनयति बालकः आनीय आगच्छति बालकः नर्तितुं गच्छति बालकः नृत्यति बालकः नर्तित्वा आगच्छति बालकः द्रष्टुं गच्छति बालकः पश्यति बालकः दृष्ट्वा आगच्छति बालकः गातुं गच्छति बालकः गायति बालकः गीत्वा आगच्छति सम्यक् ईशा भगिनी भगिनी म्यूट् अस्ति बालकः वक्तुं गच्छति बालकः वदति बालकः उक्त्वा आगच्छति बालकः पठितुं गच्छति बालकः पठति बालकः पठित्वा आगच्छति
बालकः लेखितुं गच्छति बालकः लिखति बालकः लिखित्वा आगच्छति बालकः पाठयितुं गच्छति बालकः पाठयति बालकः पाठयित्वा आगच्छति सम्यक् ईश्वरी भगिनी बालकः नन्तुम् नन्तुं बालकः नन्तुं गच्छति बालकः नमति बालकः अम, बालकः नतवति नत्वा आगच्छति नत्वा आगच्छति बालकः मेलितुं गच्छति बालकः मिलति बालकः मिलित्वा आगच्छति बालकः प्रष्टुं गच्छति बालकः पृच्छति बालकः पृष्ट्वा आगच्छति सम्यक् श्रेयस् महोदय बालकः कथयितुं कथयितुं गच्छति बालकः कथयति बालकः कथयित्वा आगच्छति बालकः पिबतुं पातुं बालकः पातुम् आगच्छति बालकः पातुं गच्छति बालकः पिबति बालकः पीत्वा आगच्छति पीत्वा आगच्छति सम्यक् उत्तमं स्वाति भगिनी स्वाति भगिनी अन्य कोऽपि वक्तुम् इच्छति वा एवं वाक्यत्रयम् उक्त्वा अभ्यासं कुर्मः वदतु मौलिकः अस्ति वा वदतु वाक्यत्रयं वदतु बालकः वक्तुं गच्छति बालकः वदति बालकः उक्त्वा आगच्छति बालकः पठितुं गच्छति बालकः पठति बालकः पठित्वा आगच्छति वदतु बालकः चलायति बालकः चलायित्वा बालकः चलायितुं गच्छति एवम् अस्ति एवं वदतु बालकः वक्तुं गच्छति वदतु बालकः वक्तुं गच्छति बालकः वक्तुं गच्छति बालकः वदति बालकः उक्त्वा आगच्छति बालकः उक्त्वा आगच्छति वदतु बालकः उक्त्वा आगच्छति बालकः पठितुं गच्छति बालकः पठितुं गच्छति बालकः पठितुं गच्छति बालकः पठति बालकः पठित्वा आगच्छति सम्यक् उत्तमम् अग्रे बालकः लिखितः बालकः लिखित्वा इति न लिखित्वा आगच्छति बालकः लेखितुं गच्छति बालकः लिखति बालकः लिखित्वा आगच्छति सम्यक् एवमस्ति अन्तिमस्तम्भद्वयस्य अभ्यासः स्पष्टं वा बालकः वक्तुं गच्छति बालकः वदति बालकः उक्त्वा आगच्छति बालकः पठितुं गच्छति बालकः पठति बालकः पठित्वा आगच्छति बालकः लेखितुं गच्छति बालकः लिखति बालकः लिखित्वा आगच्छति स्पष्टम् अन्य कोऽपि वाक्यं वक्तुम् इच्छति वा न दृष्ट्वा वदतु अरविन्दं महोदय बालकः लेखितुं गच्छति बालकः लिखति बालकः लिखित्वा आगच्छति सम्यक् ईशा भगिनी ईशा भगिनी म्यूट् अस्ति बालकः पठितुं गच्छति बालकः पठित्वा आगच्छति बालकः पठितुं गच्छति बालकः पठति बालकः पठित्वा आगच्छति सम्यक् दानिका भगिनी बालकः नन्तुं गच्छति बालकः नमति बालकः नत्वा आगच्छति सम्यक् ईश्वरी भगिनी बालकः क्रीडितुं गच्छति बालकः क्रीडति बालकः क्रीडित्वा आगच्छति श्रेयस् महोदय सम्यक् बालकः क्रीडतं
गच्छति बालकः क्रीडति बालकः क- क्रीडित्वम् आगच्छति क्रीडित्वा आगच्छति सम्यक् श्रीरञ्जनी भगिनी बालकः तरितुं गच्छति बालकः तरति बालकः तरित्वा आगच्छति तीर्त्वा तीर्त्वा आगच्छति आगच्छति सम्यक् शैली भगिनी बालकः प्रक्षालयितुं गच्छति बालकः प्रक्षालयति बालकः प्रक्षालयित्वा आगच्छति क्षालयति क्षालयित्वा प्रक्षालयति प्रक्षालयित्वा प्रक्षाल्य गच्छति गत्वा प्रक्षाल्य आगच्छति आगत्य अस्तु क्षालयति क्षालयित्वा प्रक्षालयति प्रक्षाल्य प्रक्षाल्य सम्यक् उत्तमम् मौलिक वदति वा वाक्यमेकं शीघ्रम् अनन्तरम् अग्रे गच्छामः बालकः वक्तुं गच्छति बालकः वदति बालकः वदति बालकः वदति उक्त्वा गच्छति सम्यक् उत्तमम् एवम् एवम् अन्तिमस्तम्भद्वयस्य अभ्यासं कुर्मः वाक्यत्रयम् उक्त्वा अस्तु अग्रे अपि च इति पठितवन्तः अग्रे पठामः मौलिकः अस्ति मौलिकः चायं न पिबति मौलिकः काफी न पिबति मौलिकः क्षीरं पिबति दुग्धं मौलिकः दुग्धं पिबति मौलिकः दुग्धम् एव पिबति मौलिकः चायं न पिबति मौलिकः काफी न पिबति मौलिकः दुग्धम् एव पिबति मौलिकः क्रीडति मौलिकः क्रिकेट् न क्रीडति मौलिकः फुट्बाल् न क्रीडति मौलिकः टेनिस् क्रीडति मौलिकः टेनिस् एव क्रीडति एव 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 जनकः वाटिकां न गच्छति जनकः आपणं न गच्छति जनकः कार्यालयं गच्छति जनकः कार्यालयम् एव गच्छति जनकः कार्यालयम् एव गच्छति पुत्रः गणितं न पठति पुत्रः शास्त्रं न पठति पुत्रः संस्कृतं पठति पुत्रः संस्कृतम् एव पठति एव एव वाक्यं वदामः जननी पठति रामायणं जननी रामायणम् एव पठति जननी पठति महाभारतं जननी महाभारतम् एव पठति जनकः पठति वार्तापत्रं जनकः वार्तापत्रम् एव पठति जननी पचति अन्नं जननी अन्नम् अन्नम् एव पचति पुत्रः खादति चाकलेहम् पुत्रः चाकलेहम् एव खादति पुत्रः इच्छति पायसं पुत्रः पायसम् एव इच्छति पुत्रः पठति गणितशास्त्रं पुत्रः गणितशास्त्रम् एव पठति गणितशास्त्रम् एव पठति जननी गच्छति मन्दिरं जननी मन्दिरम् एव गच्छति पुत्रः पठति पुत्रः क्रीडति क्रिकेट् पुत्रः क्रिकेट् एव क्रीडति एव सम्यक् एव जननी दूरदर्शनं न पश्यति पुत्रः दूरदर्शनं न पश्यति जनकः दूरदर्शनं पश्यति जनकः एव दूरदर्शनं पश्यति जनकः एव दूरदर्शनं पश्यति जनकः दूरवाणीं न पश्यति जनकः सङ्गणकं न पश्यति जनकः दूरदर्शनं पश्यति जनकः दूरदर्शनं एव पश्यति जनकः एव दूरदर्शनं पश्यति जनकः दूरदर्शनम् एव पश्यति
सम वाक्यानि वदामः सरलमस्ति अरविन्द महोदय जननी पचति अन्नम जननी अन्नम एव पचति पुत्रः खादति अन्नम पुत्रः अन्नम एव खादति ईश्वरी भगिनी अध्यापिका पाठयति संस्कृतम अध्यापिका संस्कृतम् एव पाठयति पुत्रः पठति संस्कृतम पुत्रः संस्कृतम् एव पठति शैली भगिनी जननी गच्छति मंदिरम जननी मन्दिरम् एव गच्छति जनकः पठति वार्तापत्रम जनकः वार्तापत्रम् एव पठति दानिका भगिनी जनकः इच्छति चायम जनकः चायम् एव इच्छति जननी पचति चायम जननी चायम् एव पचति श्रेयस महोदय मातामही पठति रामायणम मातायः मातामही रामायणम् एव पठति सम्यक् पुत्री शृणोति रामायणम पुत्री रामायणम् एवं पठयति श्रुट् एव एवं एव सम्यक् ईशा भगिनी वाक्यम् एव एकादशी दिनमस्ति एकादशी दिने जननी खादति फलम् एकादशी दिने जननी फलम् एव खादति सम्यक् जनकः कार्यालयम् एव गच्छति पुत्रः क्रिकेट् एव क्रीडति खेलति अपि सम्यक् अस्ति क्रीडति खेलति सम्यक् उत्तमं श्रीरञ्जनी भगिनी जननी मन्दिरम् एव गच्छति पुत्री चाकलेहनम् एवं खादति एवं न एव खादति जनकः दूरदर्शनम् एव पश्यति सम्यक् उत्तमं मौलिक हरे कृष्ण माताजी वदतु वाक्यम् एव उपयुज्य एव उपयुज्य वाक्यं वदतु एव सर्वे उक्तवन्तः किल अपि च एव अस्तु एकं लघुकार्यं पठामः लता गायति मम जननी गायति मम जननी लता इव मधुरं गायति मम जननी लता इव मधुरं गायति इव विराट कोहली क्रिकेट क्रीडति मम पुत्रः क्रिकेट क्रीडति मम पुत्रः विराट कोहली इव क्रिकेट क्रीडति इव संजीव कपूर पचति मम जनकः पचति मम जनकः संजीव कपूर इव सम्यक् पचति शोभना नृत्यति मम जननी नृत्यति मम जननी शोभना इव नृत्यति इव इव भीमः खादति मम सहोदरः खादति मम सहोदरः भीमः इव खादति मम सहोदरः निद्रां करोति कुम्भकर्णः निद्रां करोति मम सहोदरः निद्रां करोति मम सहोदरः कुम्भकर्णः इव निद्रां करोति इव इव जनकः पठति पुत्रः पठति पुत्रः जनकः इव पठति जनकः वदति पुत्रः वदति पुत्रः जनकः इव वदति जनकः चलति पुत्रः चलति पुत्रः जनकः इव चलति जननी पचति पुत्री पचति पुत्री जननी इव पचति जननी वदति पुत्री वदति
पुत्री जननी जननी इव जननी वदति इव वदति वदति अध्यापकः पाठयति छात्रः पाठयति छात्रः छात्र अध्यापक अध्यापकः इव इव पाठयति पाठयति छात्रः अध्यापकः इव पाठयति हम्म? जनकः भाषणं नरेन्द्रमोदीजी भाषणं करोति मम जनकः भाषणं करोति मम मम जनकः जनकः मम नरेन्द्र जनकः मोदी मोदी नरेन्द्र इव मोदी भाषणं करोति भाषणं इव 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 भाषणं करोति मम जनकः नरेन्द्र नरेन्द्र मोदीजी मोदी इव इव भाषणं भाषणं करोति भाषणं करोति करोति सम्यक् सहोदरः क्रीडति पुत्रः क्रीडति पुत्रः पुत्रः सहोदर इव सहोदरः क्रीडति इव क्रीडति हम्म। जननी गायति पुत्री गायति पुत्री जननी इव जननी इव गायति इव गायति गायति किशोरः गायति मम जनकः गायति मम जनकः मम किशोरः जनकः इव किशोरः गायति इव गायति उसेन् बोल्ट् धावति मम पुत्रः धावति मम मम पुत्रः पुत्र उसेन् बोल्ट् उसेन इव बोल्ट् धावति इव धायति धावति सम्यक् इव उत्तमम् इव ईशा भगिनी जननी गायति पुत्री गायति पुत्री जननी इव गायति श्रेयस महोदय जनकः वदति पुत्रः वदति जनकः पुत्रः पुत्रः इव वदति पुत्रः जनकः इव वदति पुत्रः जनकः इव वदति भीमः खादति मम सहोदरः खादति दानिका भगिनी मम सहोदरः भीमः इव खादति अरविन्द महोदय कुम्भकर्णः निद्रां करोति मम सहोदरः निद्रां करोति मम सहोदरः कुम्भकर्णः इव निद्रां करोति सम्यक् श्रीरञ्जनी भगिनी वाक्यं वदति वा इव मम पुत्री श्रेया घोषाल इव गायति सम्यक् उत्तमम् ईश्वरी भगिनी इव मम जननी संजीव कपूर इव पचति सम्यक् शैली भगिनी मम जनकः किं करोति मम जनकः मम अध्यापकः इव ताडयति सम्यक् श्रीरञ्जनी भगिनी उक्तवती किल मौलिका वदति वा इव शीघ्रं शीघ्रं समापयामः अन्यवर्गः अस्ति इदानीम् अन्य कोऽपि वदति वा इव एव इव जनकः चायम् एव पिबति जनकः कार्यालयम् एव गच्छति जननी पायसम् एव पचति पुत्रः मधुरम् एव इच्छति पुत्रः क्रिकेट् एव क्रीडति एव इव जननी लता इव गायति पुत्री जननी इव पचति इव सम्यक् अस्तु शान्तिमन्त्रम् उक्त्वा समापयामि ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः हरे कृष्ण हरे कृष्ण माताजि अभ्यासं कृत्वा आगच्छामः लीव् कुर्मः इदानीं प्रभुजी अस्ति
हरे कृष्णा। போனவர் வகுப்பு யாரா சொல்றீங்களா? हरे कृष्णा प्रभु। சொல்லுங்க. பிரணாம் பிரபு। போன வாரம் வந்து பிரம்மதேவர் வந்து வெவ்வேறு நபர்களுக்கு வெவ்வேறு குணங்களை வந்து படைச்சிருக்காங்க அப்படின்னு பார்த்தோம். அதாவது கருடனுக்கு வந்து அழகிய ரெக்கை உடைய தன்மையை வந்து படைச்சிருக்காங்க. அதே போல ஹிமாலய பர்வதத்துக்கு வந்து தீரத்தன்மை ஸ்டெபிலிட்டி அதை வந்து படைச்சிருக்காங்க. சமுத்திரத்துக்கு ஆழம், அதே போல சந்திரனுக்கு வந்து பிரியமான உருவத்தை உடைய குணம், சூரிய பகவானுக்கு வந்து பிரகாசமான தன்மை வந்து படைச்சிருக்காங்க. வெகு காலத்துக்கு பிறகு வந்து இது மாதிரி எல்லா குணங்களும் இருக்கக்கூடிய ஒருத்தரை வந்து, அதாவது பரீட்சித் மகாராஜா, பிருது மகாராஜா இவங்களை வந்து படைச்சாங்க. பரீட்சித் மகாராஜா வந்து கிருஷ்ணரை பத்தி தேடல்லையே வந்து இருந்தாங்க. வேதாந்த சூத்திரம் வந்து அதாதோ பிரம்ம ஜிக்ஞாசா அப்படிங்கிறதுலதான் வந்து தொடங்குகிறது. கிருஷ்ணரை வந்து நினைச்சுக்கிட்டே பரீட்சித் மகாராஜா இருந்ததுனால கிருஷ்ணர் வந்து அவங்க பரீட்சித் மகாராஜா கூடவே தான் இருந்தாரு. ஸ்ரீனிவாச ஆச்சாரியார் வந்து 6 கோஸ்வாமிஸை பத்தி சொல்லும்போது சொல்றாங்க, ஹே ராதே விரஜ தேவிக்கே சலலித்தே ஹேனந்த ஷூனோ குத்த அப்படின்னு சொல்றாங்க. அதாவது அவங்க வந்து ராதாகிருஷ்ணருடைய பிரிவின் சிந்தனையிலேயே வந்து இருந்தாங்க அப்படின்னு ஸ்ரீனிவாசாச்சாரியர் சொல்றாங்க. ஜீவ கோஸ்வாமி வந்து ஒவ்வொரு குழந்தைகளுக்குமே வந்து குழந்தை பருவத்திலேயே கிருஷ்ணர் சம்பந்தமான பதிவுகளை வந்து ஏற்படுத்தணும் அப்படிங்கிறத வந்து சொல்றாங்க. ஏன்னா அது வந்து அந்த குழந்தைங்களுடைய மனசுல வந்து நிலைச்சு இருக்கும், நிலையா வந்து பதிஞ்சிரும் அப்படின்னு சொல்றாங்க. பிரபுபாதருக்கும் ராதா கோவிந்தாவுக்கும் உள்ள இதை பத்தி பார்த்தோம் பிரபு. எப்படி வந்து சந்திரன் வந்து வளர்பிறை, அதாவது ஃபுல் மூன் டே பௌர்ணமி அன்னைக்கு வந்து கொஞ்சம் கொஞ்சமா வளர்ந்து பௌர்ணமி அன்னைக்கு முழுசா காட்சியளிக்குமோ, அதே போல பரீட்சித் மகாராஜா வந்து அவங்களுடைய தாத்தா யுதிஷ்டர் அவங்களால வந்து கொஞ்சம் கொஞ்சமா வளர்க்கப்பட்டாங்க. யுதிஷ்டர் வந்து அவருடைய உறவினர்களை வந்து கொன்னுட்டோம், அதனால வந்து நமக்கு ரொம்ப பெரிய பாவம் இருக்கு அப்படின்னு அவரு நினைச்சதுனால அஸ்வமேத யாகம் பண்ணணும் அப்படின்னு யுதிஷ்ட மகாராஜா நினைக்கிறாங்க. அதுக்கு வந்து நிறைய செல்வம் தேவைப்படும் இல்லையா, அந்த செல்வத்துக்கு என்ன வழி அப்படின்னு சொல்லி தேடுறாங்க. யுதிஷ்ட மகாராஜாவுக்கு வந்து அந்த குருக்ஷேத்திர யுத்தத்தினால எந்த பாவமும் வந்திருக்காட்டியுமே அவர் வந்து ஒரு வைஷ்ணவர் அப்படிங்கிறதுனால அவர் செய்யாத தப்புக்கும் வந்து அவரு பொறுப்பேற்றுக்கிறார். ஏன்னா வந்து அவரு அந்த போரை செஞ்சதே வந்து கிருஷ்ணருடைய திருப்திக்காக தான். அதனால வந்து அவருக்கு எந்த பாவமும் கிடையாது. இருந்தாலும் வந்து அவர் வைஷ்ணவர்ங்கிறதுனால செய்யாத தப்புக்கு பொறுப்பேற்றுக்கிறாங்க. அந்த செல்வம் வந்து அவருக்கு அஸ்வமேத யாகம் பண்றதுக்காக வேணும் அப்படின்னா அவர் நினைச்சிருந்தா அவருடைய மக்கள் கிட்ட வந்து அதிக வரிய கூட வசூலிச்சிருக்கலாம். ஆனா அவர் வந்து அது மாதிரி செய்யல. மருத்த மகாராஜா, அதாவது அவிக்ஷித் மகாராஜா அவருடைய பையன் மருத்த மகாராஜா செஞ்ச சங்கர யஜ்ஞம் பத்தி பார்த்தோம் பிரபு. அவர்கிட்ட வந்து தங்க மலையே வந்து அவருக்கு கிடைச்சிருந்துச்சு. அவருடைய நாட்டுல இருக்க மக்களுக்கு வந்து நோயே இல்லை அப்படின்னு பார்த்தோம். கலியுகத்துல வந்து 5 விஷயங்களுக்கு தடை இருக்கிறது. அதான் ஃபர்ஸ்ட் வந்து அஸ்வமேத யாகம், கோமேத யாகம், சந்நியாசம், முன்னோர்களுக்கு சிராதத்துல மருத்துவ அவர் அவரோட வாழ்க்கை மொழியே இருந்தாங்க அப்படின்னு பார்த்தோம். மருத்த மகாராஜா விட்டுட்டு போன தங்கம், அதாவது அவர் தானமா கொடுத்த அந்த பிராமணர்களோட தங்கம், அந்த தங்கத்தை வச்சு யுதிஷ்ட மகாராஜா 3 அஸ்வமேத யாகம் பண்றாங்க அப்படின்னு பார்த்தோம் பிரபு. அதை வந்து கிருஷ்ணர் அந்த தங்கத்தை வந்து எடுத்துக்க சொல்றாங்க. யாரும் வந்து அப்ப அதை எடுத்துக்கலையா அப்படின்னு நம்ம நினைச்சோம் அப்படின்னா அந்த மக்கள் எல்லாமே வந்து
அதை யாரும் எடுத்துக்கிற நிலைமையில இல்ல. அவங்களுக்கு யாருக்கும் அது தேவைப்படக்கூட இல்ல. அதனால அவங்க வந்து அந்த அளவுக்கு வளமா இருந்தாங்க அப்படின்னு சொல்லி பார்த்தோம் பிரபு. அந்த அளவுக்கு தங்கம் வந்து யாருக்கும் தேவைப்படலை அப்படின்னு பார்த்தோம். நமக்கு வந்து என்ன செல்வம் கொடுக்கப்பட்டிருக்கோ அதுதான் வந்து நமக்குரியது. மற்றவர்களுடைய செல்வத்து மேல ஆசைப்படக்கூடாது. இதை வந்து திருவள்ளுவர் கூட சொல்றாங்க. நம்மளுடைய செல்வம் வந்து இருக்கணும், நம்மள்ட்டே இருக்கணும், அதை வந்து நம்ம பாதுகாக்கணும் அப்படின்னு இருக்கிறதுக்கான வழி என்னன்னா பிறருடைய கைப்பொருளை வந்து விரும்பாம இருக்கிறது அப்படின்னு சொல்லி திருவள்ளுவர் சொல்ற. அதே போல தர்மத்தை கடைபிடித்து சம்பாதிக்கணும் அப்படின்னு நினைக்கிறவங்க கிட்ட லக்ஷ்மி தேவி வந்து தானாவே குடியிருக்காங்க அப்படின்னு திருவள்ளுவர் சொல்லியிருக்காருன்னு பார்த்த பிரபு. அப்புறம் யாகங்களை முறையா செய்வதற்கு தகுந்த பயிற்சி பெற்ற பிராமணர்களுடைய தேவை பத்தி பிரபுபாதர் வந்து விளக்கி கூறியிருந்தாங்க பிரபு. ஹரே கிருஷ்ணா. ரொம்ப நல்லா சொன்னீங்க. 12th ரிசல்ட்லாம் வந்துருச்சா? ஹரே கிருஷ்ணா. ஹரே கிருஷ்ணா. இல்ல பிரபு. கேக்குதா? மே கடைசியில் வருமா? இல்ல பிரபு. 8th சொல்லியிருக்காங்க பிரபு. மே 8th. பேசுறது கேக்குதா பிரபு? ஆமா பிரபு, மே 8 சொல்லியிருக்காங்க பிரபு. சரி. பிளஸ் பண்ணுங்க பிரபு. சரி, நீ வகுப்பு ஆரம்பிப்போம். ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. நாராயணம் நமஸ்கிருத்ய நரம் சைவ நரோத்தமம் தேவீம் சரஸ்வதீம் வியாசம் ததோ ஜெயமுதீரயேத். நஷ்டப்ராயேஷ்வபத்ரேஷு நித்யம் பாகவத